अथैकत्रिंशोऽध्यायः। गोप्य ऊचुः जयति तेऽधिकम् जन्मना प्रजः श्रयत इन्दिरा शाश्वतत्रहि दयितदृश्यताम् दीक्षुतावका त्वयि धृतासवस्त्वां विचिन्वते शरदुदासये साधु जातसात् शरशिजोदर श्रीमुसादृशा सुरतनाथते सुरकदासिका वरदनिघ्नतो नेह किं वदः विषजलाप्ययाद् व्यालराक्षसाद् वरशमारुताद् वैतुतालनात् वृषमयात्मजात् विश्वतोभयात् दृशमते वयं रक्षितामुः न खलु गोपिका नन्दनो भवा नखिल देहिनामन्तरात्मद्रेक विखन साधितो विश्वगुप्तये सख उदेवान् सात्वतां कुले विरचिता भयं वृष्णिगुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहम् कान्तकामदम् शिरसि देहिनः श्रीकराग्रहम् व्रजजनातिहन् वीरयोषिताम् निजजनस्मया ध्वंसनस्मिता भज सखे भवात् किङ्करीष्मनो जलरुहाननम् चारुदर्शय प्रणतदेहिनां पापकर्षणम् तृणचरानुगम् श्रीनिकेतनम् फणिफणार्पितम् ते पदाम्बुजम् कृणुकुचे सुनः कृन्दिरेक्षयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यति रघरसीधुना प्याययस्वनम् तवामृतम् तप्तजीविनम् कविभिरीडितम् कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततम् भुवि गृह्णन्ति ते भूरिका जना सहसितं प्रिया प्रेमवीक्षणम् विहरणं च ते ज्ञानमङ्गलम् रहसि संविदो यारिस्पृशः कुहकनो मनः क्षोभयन्ति चलसि यद् प्रजा चारयन् पशून् नलिन सुन्दरम् नाथ ते पदम् शिलतृणाङ्कुरैः सीदतीतिनः कलिलतां मनः कान्त गच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननम् बिभ्रतावृतम् घनरजस्वरम् दर्शयन् मुहुर् मनसि न स्मरम् वीरयच्छसि प्रणतकामदम् पद्मचाचितम् धरणिमण्डनम् ध्येयमापदि चरणपङ्कजम् सन्तमम् च ते रमणनस्तने स्मर्पयादिहन् सुरतवर्धनम् शोकनाशनम् स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवे स्मारणम् नृणाम् वितरवीरनास्ते
हस्ते धरामृतम् अटति यद्भवान् हीनकाननम् त्रुटियुगायते त्वामपश्यताम् कुटिलकुन्तलम् श्रीमुखं च ते जड उदीक्ष्यताम् पक्ष्मकृदृशाम् प्रतिसुतान्वया भ्रातृबान्धवान् अतिविलङ्घ्यते त्यच्युतागता गतिविशस्तमोदकीतमोहिता हितभयोसिता कस्य जिन्निसि रहसि संविदम् रीक्षयोदयम् प्रहसिताननम् प्रेमवीक्षणम् बृहदुरस्त्रियो वीक्ष्यतामते मुहुरति स्पृहा मुह्यते मनः व्रजवनौकसाम् व्यक्तिरङ्गते वृजिनहन्त्यलम् विश्वमङ्गलम् त्यजमनार्चना स्वस्पृहात्मनम् स्वजनहृद्रुजाम् यन्निषूदनम् यत्ते सुजातचरणाम्बुरुहं स्तनेषु स्फीतासने प्रियगभीमयि कर्कशेषु तेनाटवीमटसि तद् व्यथतेन किं स्वेद पूर्पादिभिर्भ्रमतिभिर्भवदायुषाम् नमः। मेरो 20 चोटि जति गल्ती भयो।